बिन्दु निश्चन्द विलोप नीयां मूर्तिं तवानन्द सुधा प्रसूतिं विपच्चित चेतसि भावयन्ते वेलामुदर मिव दुग्ध सिन्धो मनोगतं पश्यति यः सदां त्वां मनीषीणां मानस राजहंसं स्वयं पुरोभाव विवाद भाजः किं कुर्वते तस्य गिरो यदार्हम् अपि क्षणार्धं कलयन्ति ये त्वाम् आप्लावयन्तं विशदै मयूखै वाचां प्रवाहै अनिवारि तैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवद्यान सुधापि शेकात् वहन्ति धन्या पुलकानो बन्धम् अलक्षिते क्वापि निरूढ मूलम् अङ्गेषु इवानन्ददु मङ्कुरन्तम्।